दत्तात्रेय द्वादशनाम स्तोत्रम् प्रथमस्तु महायोगी प्रभुरीश्वरः तृतीयश्च त्रिमूर्तिश्च चतुर्थो ज्ञानसागरः पञ्चमो ज्ञानविज्ञानं षष्ठ स सप्तमः पुण्डरीकाक्षो अष्टमो देववल्लभः नवमो नन्ददेवेश दशमानन्ददायकः एकादशमहारुद्रो द्वादशः करुणाकरः एतानि द्वादशनामानि दत्तात्रेयमहात्मनः मन्त्रराजेति विख्यातं दत्तात्रेयो हरः परः क्षयापस्मारकुष्ठादितापज्वरनिवारणम् राजद्वारे पते घोरे सङ्ग्रामेषु जलान्तरे गिरेर्गुहान्तरेरण्ये व्याघ्रचोरभयादिषु आवर्तनसहस्रेषु लभते वाञ्छितं फलम् त्रिकाले यः पठे नित्यं मोक्षसिद्धिमवाप्नुयातु दत्तात्रेय सदा रक्षेत्यसः सत्यं न संशयः विद्यार्थी लभते विद्यां रोगात् प्रमुच्यते अपुत्रो लभते पुत्रं लभते धनम् अभार्यो लभते भार्यां सुखार्थी लभते सुखम्, मुच्यते सर्वपापेभ्यो सर्वदा विजयी भवेत् इति श्रीदत्तात्रेय द्वादशनामस्तोत्रं सम्पूर्णम्